श्रीलक्ष्म्यष्टोत्तरशतनामस्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्यः श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवि साधु महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भक्तिमुक्तिदम्। राजवश्यकरं दिव्यं गुह्यात्तरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधिनां नित्यदायकं समस्तदेवसंसेव्य अणिमाधुष्टसिद्धिदम्। किमत्र बहुनोक्तेन देवी प्राक्तच्छदायकं तव प्रीत्या वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्य महालक्ष्म्यष्टदेवता क्लीं बीजं वदमित्युक्तं शक्तिस्तु भुवनेश्वरी अगन्यासकरन्यास इत्यादि प्रकीर्तिता। अथ ध्यानम्। वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजसङ्घपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयनी सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद मह्यं हरिः ॐ। प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पदमालयां पदमां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्त्यां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकाम् अमृतां देवतां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसाद विमुखप्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं वष्टीं सीमां शिवकरीं सतीं विमलां विश्वजननीं दष्ट्यं दारिद्र्यनाशिनीं प्रतपस्करणीं शान्तां शुक्लवाल्यवरां श्रियां भास्करीं बिल्लनिलयां वरारोहा यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रवीणः सौम्यां शुभप्रदां
नृपवे स्मगतानन्दां वरलक्ष्मीं वसप्रदां स्वां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्।